आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्तिव्रजैरिव घनागनमण्डलैर्द्यामावृण्वती विरुरुचे किल वर्षवेळा आशाशु शीतलतरासु पयोदतोयैः आशासिताप्तिविवशेषु च सज्जनेषु नैषाकरोदयविधौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीः बाल्यस्पृशापि वपुषा ददुषा विभूतिर्वुद्यत्किरीटकनकाङ्गदहारभासा शङ्कारिवारिजगदापरिभासितेन मेघासितेन परिलेसितसूतिगेः वक्षस्थलीसुकनिलीनविलासि लक्ष्मीमन्दाक्षलक्षितकटाक्ष विमोक्षभेदैः तन्मन्दिरस्य खलकं सकृतामलक्ष्मीमुन्मार्जयन्निव विरेजितवासुदेव शौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्षनिजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदार्द्रस्तुष्टाव दृष्टिमकरन्दरसो भवन्तम् देव प्रसीद परपूरुषतापवल्ली निर्लीनिदात्र समनेत्र कलाविलासिन् खेधानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादितेन मुदितेन चिरन्नुतो भोः मात्रा च नेत्र सलिलास्तृतगात्रवल्या स्तोत्रैरभिष्टुतगुणकरुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिपोध्यताभ्यां मातुर्गिरादधित मानुषबालवेषम् त्वत्प्रेरितस्तदनुनन्दतनूजया ते व्युत्यासमारचयितुं सखिशूरसूनु त्वां हस्तयोरधितचित्तविधार्यमार्यैः अम्बोरुहस्तकलहं सकिशोररम्यम् जाता तदा पशुपसद्मनियोगनिद्रा विमुद्रितमथा कृतपौरलोकं त्वत्प्रेरणात् किमिव चित्रमचेतनैर्यद्वारैः स्वयं व्यघटि सङ्घटितैः सुगाढं शेषेण भरिभणवारितवारिणात् स्वैरं प्रदर्शितपथो मणिदीपितेन त्वं धारयन् सकलु धन्यतमप्रतस्ते सोऽयं त्वमीश मम नाशय रोगवेगान्।